यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः शारदाम्बिकायाः कृपा कटाक्षेण भवद्विधानां विदुषां च प्रत्यक्ष साहाय्येन व्यासश्री परिवारस्य इयं ज्ञानगंगा यात्रा प्रवाहिता अस्ति। प्रायशः वर्षत्रयात् पूर्वम् अस्याः यात्रायाः प्रारम्भः। तत्र भारतस्य लब्धप्रतिष्ठ विश्वविद्यालयेषु विद्वांसः समागताः सन्तः अत्र स्वकीयं भाषणामृतं प्रदत्तवन्तः। अद्यापि विद्वांसः आगत्य स्वकीयम् अनुभवं स्वकीयं शास्त्रपारदर्शितां च उपस्थापयन्ति। तेन न केवलं वयं जे अत्र उपस्थिताः अपि तु यूट्यूब माध्यमेन संस्कृतस्य छात्राः गवेषकाः अध्यापकाः मार्गदर्शकाः गुरवः अपि कदाचित् उपकृताः भवन्ति। एतदर्थं भगवत्याः महान् आशीर्वादः वर्तते, विदुषामपि महान् आशीर्वादः वर्तते। अस्माकं यात्रा अविच्छिन्न धारया एव प्रचलति। अस्तु, अस्मिन् क्रमे अद्य अस्माभिः सह संयुक्ताः सन्ति युवानः विद्वांसः। तिरुपति, कोलकाता, वाराणसी प्रभृति संस्कृत अनुष्ठानेषु सफलतया कार्यं कृत्वा इदानीं विश्व प्रसिद्ध काशी हिंदू विश्वविद्यालयस्य वैदिक दर्शन विभागे सांख्य विभागे इमे सहचार्यत्वेन कार्यं कुर्वन्ति अस्माकं प्रियमित्रवर्याः पंडित परंपरायाः मूर्धन्यभूताः युवानः विद्वांसः। एतेषां पितृपादाः आचार्यः चन्द्रमौळि द्विवेदी महोदयाः विशिष्टाः आलंकारिकाः सांख्याचार्याः वेदान्तिनः वैयाकरणस्य व्यक्तिविवेकस्य उपरि आचार्याणां महती टीका वर्तते। रसगंगाधरस्य उपरि तलस्पर्शिषा वर्तते। न्यायशास्त्रे धुरीणः विद्वांसः। तेषाम् इमे तु पुत्राः आचार्यः शशिकान्त द्विवेदी महोदयः। शशिकान्त द्विवेदी महोदयाः बहुषु शास्त्रेषु दक्षाः, विशेषतः सांख्य दर्शने, योग दर्शने, साहित्य शास्त्रे, अलंकार शास्त्रे, व्याकरण शास्त्रे एतेषां महती गतिः वर्तते। एतेषां तलस्पर्शिता इतः पूर्वम् अत्रैव पटले अस्माभिः समुपलब्धा अनुभूता च। अद्य महादेव पाण्डेय महोदयानाम् इमे तु सुमेरुपीठाधीशाः सन्ति, तार्किकाः सन्ति, आलंकारिकाः सन्ति, कवयः सन्ति। तेषां कृतिषु गवेषणाधारा विषयः अयं नवीनः। अतः ते आचार्याः आगत्य इदानीं ये अस्माकं गवेषकाः सन्ति तेषां कृतीनाम् उपरि कथं गवेषणं करिष्यन्ति, कृतीनां सामान्य परिचयः कः इत्यादि विषयेषु शशिकान्त द्विवेदी महोदयाः एव स्वकीयं व्याख्यानम् उपस्थापयिष्यन्ति। अद्य अस्माकं पटले यथा पूर्वस्मिन् कार्यक्रमे आचार्यः आसन् तथैव अत्र भारतस्य प्रायशः कोणानुकोणतः विद्वांसः वर्तन्ते। अस्माकं हरियाणा प्रदेशात् पूर्णचंद्र महोदयाः सन्ति, केरल प्रदेशात् नारायण महोदयाः सन्ति, दिल्लीतः विश्वनाथ वर्तते, शृंगेरीतः दुर्गा शर्मा, अस्माकं प्रशांत कुमार महला महोदयाः, इमे बहवः आचार्याः, प्रगति कृष्ण महोदयाः झारखण्डतः, तो बहवः आचार्याः सन्ति।
तत्र अस्माकं शाब्दिकाः कनिष्ठ भ्रातरः प्रशांत कुमार महला महोदय ये तो रायगंज विश्वविद्यालये संस्कृत विभागस्य अध्यक्षत्वेन कार्यं कुर्वन्ति। ते अस्माकं संयोजकाः सन्ति, मञ्चपरिचालकाः सन्ति। दुर्गाशरणरथ महोदयाः अस्माकं व्यासश्री पटलस्य एव नान्दी वाक्य उपस्थापकाः शृंगेरी राजीव गांधी परिसर केन्द्रीय संस्कृत विश्वविद्यालयस्य अपि वेद विभागीय अध्यापकाः सन्ति। ते मंगलवाक्यम् उपस्थापयिष्यन्ति। आचार्य हरिकृष्ण सत्पथी महोदयाः ते तु अस्माकम् अध्यक्षं वक्ष्यन्तु। तेषां विषये परिचयस्य आवश्यकता नास्ति। वयं सर्वे जानीमः, स्वयमेव संस्कृत माता तेषां कंठे विराजते। उमाकांत पंडा महोदया अपि समागताः सन्ति। अस्माकं महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य निर्देशकाः सन्ति। अन्येपि अस्माकं प्रियांसः विद्वांसः मित्रमणयः सन्ति। आगच्छन्तु। इदानीं तु दुर्गा पूजायाः अवसरः। अद्य तु महान् दिवसः भवति। पुण्य कार्तिक मासस्य प्रथम दिवसे काशी विदुषामेव परिचयः अत्र भविष्यति। तेषां कृतिषु गवेषणाधारा कथं स्यात् तस्मिन् विषये चर्चा भविष्यति। वयं सर्वे मिलित्वा संस्कृतामृतमेव पास्यामः। अहम् इदानीम् अनुरुन्धे दुर्गाशरणरथ महोदया एव नान्दीवाक्यम् उपस्थापयिष्यन्ति। तदनन्तरं प्रशांत कुमार महला महोदया एव स्वकीयं कार्यम् अग्रे सारयिष्यन्ति। अस्तु, दुर्गाशरणरथ महोदया सम्प्रार्थन्ते, नान्दीवाक्यम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। वयग्ंसो मौरते तव मनस्तनूषु बिभ्रातः प्रजावन्तः सचेमहि। एष ते रुद्रभागः सहस्रस्रां वीकयातञ्जूषस्व स्वाहा। एष ते रुद्रभाग आखुस्ते पशुः अवरुद्रमदे मह्यव देवन्त्र्यम्बकम्। यथा नो वस्य संस्करद्यथा नो श्रेया संस्करद्यथा नो व्यवसाययात्। भेषजमासि भेषजङ्गवेषवाहाय पुरुषाय भेषजम् सुगमेशाय मेष्यै। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योरमक्षीयमामृतात्। एतेन रुद्रावसेन परुमूजावतोतिः। अवातत धनमापिना कावसः कृत्तिवासा अहिग्नो सन्नः शिवः शान्तोति। हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयमान्यः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतमातुः योग्यतमा पुत्राः विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः आचार्याः हरिकृष्ण सत्पथी महोदयाः भवताम् आदौ अत्र स्वागतं करोमि। व्यासश्री पक्षतः भवताम् आशीर्वादेन अयं कार्यक्रमः प्रचलति सर्वे वयं जानीमः। इति हेतोः भवतां सर्वेषां पुरतः सर्वादौ अहमत्र स्वागतं करोमि। पुनश्च कार्यक्रमस्य ये भवन्ति समन्वयकाः प्रसिद्धाः आलङ्कारिकाः तलस्पर्शिनः विद्वांसः महान्तः कवयः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः छात्राणां कृते दत्तप्राणाः ते सन्ति। प्रति रविवासरं छात्राणाम् उपकारार्थं नूतनं विषयं नीत्वा अत्र आधारपुरुषान् आहूय कार्यक्रमम् आयोजयन्ति। इति हेतोः तेषामपि व्यासश्री परिवार पक्षतः सर्वादौ अहं स्वागतं करोमि। अपि च अद्य अस्माकं महत् सौभाग्यम् अद्य अस्माकं आधारपुरुषाः ते भवन्ति शशिकान्त दीदी महोदयाः। ते तत्र बनारस हिंदू विश्वविद्यालयस्य वैदिक
दर्शनविभागस्य सहायक अध्यापकत्वेन कार्यं कुर्वन्ति। तेषां विषये भवन्तः सर्वे श्रुतवन्तः, अस्माकं समन्वयकरूपेण प्रतिपादितवन्तः। ते भवन्ति महान्तहङ्कारिकाः, अपि च साङ्ख्यशास्त्रेषु कृतभूरिपः। ते पितरः अपि साङ्ख्यशास्त्रे अपि च अलङ्कारस्यपि महान्तः विद्वांसः आसन् इति वयं सर्वे श्रुतवन्तः। अतः महत् सौभाग्यं ते अद्य अस्माकम् आमन्त्रणं स्वीकृत्य अत्र उपस्थिताः सन्ति। तेषाम् आलोच्य विषयः वर्तते सुमेरुपीठाधीश्वराणां कवि तार्किक चक्रवर्ती महादेव पाण्डेयानीषु गवेषणाधारा इति। विषयोऽयं नूतनः वर्तते। इतः पूर्वम् अस्मिन् विषये न कोऽपि अत्र चर्चां कृतवान्। अयं विषयः अस्माकं छात्राणां कृते नूतनः, न केवलं छात्राणां कृते, अस्माकं समेषां कृते अयं विषयः नूतनः वर्तते। अत्र महादेव पाण्डेयानां कृतिषु का गवेषणाधारा वर्तते। कुत्र कुत्र वा कं विषयम् आधारीकृत्य छात्राः गवेषणं कर्तुं प्रभवेयुः अस्मिन् विषये अद्य वयं शृण्मः। इति हेतुः तेषां महोदयानां कार्यक्रमस्य प्रारम्भे अहं स्वागतं साधुवादं च विनिवेदयामि। पुनश्च भवन्तः जानन्ति, प्रति रविवासरम् अस्माभिः सह संयोजिताः सन्ति भारतवर्षस्य कोणानुकोणतः बहवः विद्वांसः, शोधछात्राः, आचार्याः, मार्गनिर्देशकाः, गवेषकाः। तेषु अत्र अस्माभिः सह अद्य संयोजिताः सन्ति तिरुपति केन्द्रीय संस्कृत विश्वविद्यालयात् श्री ललिताराणी महोदयाः, तत्र गंगाधर मेहर विश्वविद्यालयतः सुनेली देवी महोदयाः, पुनश्च शृंगेरीतः अस्माभिः सह संयोजिताः सन्ति दुर्गाचरण रथ महोदयाः, जे कार्यक्रमस्य प्रारम्भे नान्दीवाक्यं वैदिकवाक्यम् उपस्थापयन्ति। तेषामपि अत्र अहं स्वागतं विदधामि। पुनश्च झारखण्ड प्रदेशतः गतिकृष्ण पाणिग्राही महोदयाः, नारायण नम्बोदरी महोदयाः केरलतः संयोजिताः सन्ति। पुनश्च पूर्णचंद्र उपाध्याय महोदयाः गुर्जर प्रदेशतः पुजारा महोदयाः, मातृकल्पाः सावित्री सत्पथी महोदयाः। तत्र अस्य कार्यक्रमस्य जे भवन्ति निर्देशकाः उमाकान्त पण्डा महोदयाः अस्माभिः सह संयोजिताः सन्ति। अत्र उपस्थित समेभ्यः आदौ अहं स्वागतं करोमि। भवन्तः जानन्ति, कार्यक्रमस्य प्रारम्भे अस्माकं सभापतयः अस्माकं कृते आशीर्वादं प्रयच्छन्ति, अपि च अस्य कार्यक्रमस्य उद्देश्यं, कार्यक्रमस्य बीजं किं तस्मिन् विषये ते उपस्थापयिष्यन्ति। इति हेतोः आचार्याः अनुरुध्यन्ते आशीर्वादवचन पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यं च प्रकटीकुर्वन्तु। आचार्याः। धन्यवादाः महला महोदयाः, सर्वेभ्यः नमो नमः। बुद्धेश्वरस्य कृते अस्माकं सर्वेषां साधुवादाः समर्प्यन्ते। अत्र व्यासश्री परिवारेण सह संयुक्तेभ्यः सर्वेभ्यः वयं कृतज्ञतां विनिवेदयामः। अस्मादृशानां ज्येष्ठानाम् आशीर्वादेन किमिति सत्यं यत् महला महोदयैः उक्तं, किन्तु सर्वदा अस्माभिः एतदेव मनसि स्मरणीयं यत् संगच्छध्वं संवदध्वं शम्भो मनांसि जानताम् देवा भागं यथा पूर्वे संजानाना उपासते। यत् किमपि कमस्माभिः सम्पाद्यते तत्र यद्यपि कापि सिद्धिः अभिप्राप्यते तर्हि तत्र कारणं भवति अस्माकं सामूहिकी शक्तिः। सामूहिकी शक्तिं विना अस्माभिः किमपि कर्तुं न शक्यते। एतदर्थं सम्प्रति परिचालना प्रसंगे, अनुष्ठानान् परिचालना प्रसंगे टीम स्पिरिट इति विषये आधिक्यं प्राधान्यमेव प्रदीयते। अतः पुनरेकवारम् अस्माकं महर्षि व्यासदेव गवेषणा प्रतिष्ठान पक्षतः इदं यत् साप्ताहिकम् आलोचना चक्रं बहुवर्षेभ्यः आरभ्य एव प्रचलति, तत्र अस्माकं
सर्वे सहृदयाः परिवारस्य सदस्याः योगदानं कुर्वन्ति तेभ्यः पुनरेकवारम् अहम् अस्माकम् अनुष्ठानपक्षतः कृतज्ञतां विनिवेदयामि। भवन्तः सर्वे जानन्ति सम्प्रति अस्माकं भारतीयानां कृते एकमेव अस्माकं लक्ष्यं विद्यते। तत् लक्ष्यं भवति वन अर्थ वन फैमिली वन फ्यूचर, अर्थात अस्माकं सर्वेषाम् एका एव वासभूमिः, सा भूमिः यथा वेदे उक्तं माता भूमिः पुत्रोऽहं पृथिव्याः। अतः वन अर्थ सर्वे वयं जाति धर्म निर्विशेषेण यस्यां भूमौ वयं निवसामः सा भूमिः एका एव अखण्डा भूमिः एव वन अर्थ। एंड तस्मिन् समये अस्माकमपि वन फैमिली वन एकः एव परिवारः। सः परिवारः भवति व्यासस्य परिवारः, सः परिवारः भवति संस्कृतस्य परिवारः, सः परिवारः भवति संस्कार संपन्नः परिवारः। वन फ्यूचर अर्थात संस्कृत राष्ट्र निर्माणमेव अस्माकं भविष्य योजना एव विद्यते। अर्थात अस्माकं यत् कार्यं सम्प्रति अस्माभिः क्रियते तस्य आभिमुख्यम् उद्देश्यं भवति यत् सर्वे जनाः संस्कृत माध्यमेन संस्कार संपन्नाः भवन्तु, भारतम् एकं संस्कार संपन्नं राष्ट्रं भवतु। न केवलमत्र जनाः अपितु मनुष्येतराः अपि प्राणिनः तेपि यथा पूर्व भारते पूर्वस्मिन् काले पूर्वतन प्राचीन काले एव पक्षिणः पशवः अपि संस्कृतेन वार्तालापं कृत्वा संस्कार संपन्नाः सञ्जाताः। सः शुकः भवतु अथवा अन्य कश्चन पक्षी भवतु, जगद्ध्रुवं वा जगदध्रुवं वा किरांगना यत्र गिरो गिरन्ति, अथवा हनुमान भवतु एकः पशुः रामचन्द्रस्य जः सार्थक समर्थ दूतरूपेण आत्मनः एव गौरवं प्रतिपादितवान्। संस्कार वाल्मीकिः रामचन्द्रः कथयति हनुमतः वचनस्य श्रवणानन्तरं तये रक्षण अयमेव हनुमान् जादृशीं वाचं कथयति। भवन्तः जानन्ति कीदृशी वाच किद्वाकेव तेन उच्यते संस्कार क्रम संपन्नाम् अद्भुताम् अविलंबिताम् उच्चारयति कल्याणीं सर्वेषां हृदय हर्षिणीं हृदय हर्षिणीम्। अर्थात अयं हनुमान यदा कथयति तदा अस्य वाणी भवति एवं मधुरा एवं सरसा भवति यथा रामचन्द्रः कथयति संस्कार क्रम संपन्ना यं वाणी पुनः अद्भुताम् अपूर्वं यद् वस्तु प्रथयति विना कलामिति अपूर्ववत्ता तत्र विद्यते। तदनन्तरम् अद्भुताम् अविलंबिताम् धीरं कथयति वाचं हृदय हर्षिणीं हृदयाह्लादिनीं। काव्यं भवति अस्माकं हृदयाह्लादि शब्दार्थ जुगलमेव काव्यं। यथा आनन्दवर्धनेन उक्तम् अहं तु कदाचित् चिन्तयामि तदेव काव्यस्य एव प्रकृतं लक्षणं हृदयाह्लादि शब्दार्थ जुगलम्, यस्य पठनानन्तरं श्रवणानन्तरं सहृदयानां पाठकानां यदि आनन्दः मनसि समुदेति तर्हि तदेव सर्वश्रेष्ठम् उत्तमोत्तमं काव्यं भवति। अतः हनुमवाणी सर्वश्रेष्ठा सर्वोत्तमा सर्वमधुरा एव आसीत्। किमर्थं न उच्चारयति कल्याणी सर्वेषां मंगलकारिणी यं वाणी। अतः फ्यूचर संस्कार संपन्न राष्ट्र निर्माणम् अस्माकमेव भविष्य लक्ष्यमेव भवति। अतः यथा अस्माकं विदे इदं न केवलं स्लोगान भवति अपितु आह्वानम् अपि भवति।
आह्वानस्य क्रियान्वयनं कर्तुं कस्यचित् सामर्थ्यम् अस्ति। अहं तु सविनयं कथयिष्यामि अस्माकं व्यासश्री परिवारस्य कुतः अयमेव देशः, न कस्यचित् व्यक्ति विशेषस्य देश, न कस्यचित् राष्ट्रनायकस्य देशः, न कस्यचित् राजनीति देशः, न कस्यचित् राज्ञः देशः, अपि तु अयं देशः व्यासस्य देशः, वाल्मीकेः देशः, तस्य देशः, साहित्यिकानां देशः, दार्शनिकानां देशः, ऋषीणां देशः, महर्षीणां देशः, ब्रह्मणां देशः। अतः अस्माकं अत्र यथा आलोचनं भवति, मुख्यम् उद्देश्यं यथा महला महोदयेन उक्तं, यथा आभिमुख्यं तदेव अहं कथयिष्यामि, तदेव लक्ष्यं। वन अर्थ, वन फैमिली एंड वन फ्यूचर। माता भूमि पुत्रोऽहं पृथिव्याः संस्कृतमाधारीकृत्य वयम् एक एव परिवारे संपृक्ताः। सः तु व्यासद्वारः वा संस्कृत परिवारः। एकमेव राष्ट्र निर्माणम् अस्माकं लक्ष्यं, यस्मिन् राष्ट्रे सर्वे संस्कार सम्मः भविष्यन्ति, संस्कृतज्ञाः भविष्यन्ति, संस्कृतेन वार्तां कर्तुं समर्थाः भविष्यन्ति, संस्कृत भाषा सर्वेषां मातृभाषा भविष्यति। भवतु केचन कथयन्ति, ते तु निन्दकाः समालोचकाः कथयन्ति संस्कृत भाषा मृता। नहीं, संस्कृत भाषा मृता नहीं, संस्कृत भाषा अमृता एव। संस्कृतस्य जा धारा बहु कालात् धारावाहिकतया वा अप्रतिहततया प्रवहमाना आसीत्, सापि कदाचित् क्षीयमाणा भवति। गंगायाः धारा यथा हरिद्वारे प्रबल स्रोतस्विनी रूपेण गंगा प्रवहति, कदाचित् गंगायाः क्षीणा भवति, नद्याः धारा क्षीणा भवति, किंतु कदाचित् जाह्नवी कदाचित् मृता न भवति। जाह्नव्याः धारा भगीरथात् निःसृता, हिमालयात् प्रभूता संभूता, सा अद्यापि प्रवहमाना दृश्यते। अतः तथैव संस्कृत भाषायाः धारा। सम्प्रति अस्माभिः यदा आलोचना क्रियते, प्राचीन भारते संस्कृत भाषायाः संस्कृत शास्त्राणां कथं संरचना आसीत्, कथम् आलोचनम् आसीत्, तद् विषये अस्माभिः शताधिकानि आलोचनाचक्राणि अत्र अनुष्ठितानि। अस्माकं सा एव बौद्धिकपत्तिः अस्माकं सम्पत्तिर्भवति, सा एव सम्पत्तिः अस्माकम् ऐतिह्यमयी सांस्कृतिक गौरवमयी सम्पत्तिः एव भवति। अतः तस्मिन् विषये आलोचनं कृतं। सम्प्रति अस्माभिः प्रतिपाद्यते यत् इयं भाषा न मृता, इयं भाषा अमृता। भवतु विराज राजेन्द्र मिश्र महोदयाः भवन्तु, वा राधावल्लभ त्रिपाठी महोदयान्तु, वा GSR कृष्णमूर्ति महोदयाः भवन्तु, राम सूर्यनारायण महोदयाः भवन्तु, वा अस्माकम् उत्कल प्रदेशे यथा प्रफुल्ल मिश्रतयः विद्वांसः, ते सर्वे भवन्तु। तेषां रमाकान्त महोदयाः सर्वे किं कुर्वन्ति? स्वरचना संभार द्वारा इमामेव संस्कृत जाह्नव्याः धारां पुष्कलां रुद्धिमतीं समृद्धामेव कुर्वन्ति। तस्याः धारायाः विषये सम्प्रति अस्माकं परिवारपक्षतः आलोचनं क्रियते। अद्य तु अस्माकं सौभाग्य महादेव पाण्डेयानां जेतु आसन् अस्माकं महान्तः तर्कवाचस्पतयः नैयायिकाः सुमेरुपीठाधीश्वराः सम्प्रति ते विद्यन्ते। ते तु जगद्गुरु शंकराचार्य सदृशाः महान्तः पूज्याः एव भवन्ति। ते कवयः, ते तार्किकाः, ते तर्कवाचस्पतयः, ते दार्शनिकाः, आलंकारिकाः, ते भवन्ति महादेव पाण्डेय महोदयाः। तेषां कृतिषु गवेषणाधारा, तेषां काः कृतयः विद्यन्ते। प्रवहमानाम् इमां संस्कृत जाह्नवी धारां पुष्कलां समृद्धां कर्तुं तेषां महादेव पाण्डेयानां किं योगदानं विद्यते। कथम् इयं धारा
तादृशैः जनैः एव सम्प्रति जीविता विद्यते तत् प्रमाणयितुम् अद्य ते विद्यन्ते एकम् आधारपुरुषाः ते अस्माकं सर्वेषां श्रद्धेयाः सहृदयाः एव। मम तु अनुजकल्पाः एव भवन्ति। कदाचित् तत्र शशिकान्तं जहं पश्यामि तदा मम तस्योपरि पुत्र स्नेहः भवति। सः महान् तेजस्वी बालकः। सः सम्प्रति काशी हिंदू विश्वविद्यालये एव आचार्य रूपेण वा उपाचार्य रूपेण कार्यं करोति। महान् कविः दार्शनिकः संस्कार संपन्नः एकः विद्वान् बालकः विद्वान् भवति। अस्माकं सर्वेषाम् आदरणीयः सर्वेषां श्रद्धेयः सः आधार पुरुष रूपेण महादेव पाण्डेयानां कृतिषु गवेषणाधारा प्रसंगम् आधारीकृत्य स्वकीयम् उपस्थापनं प्रदास्यति। अहं मम दृढ्यान् विश्वासः विद्यते व्यासश्री परिवारे सार्धं ये संयुक्ताः सन्ति तेषां महती उन्नतिर्भविष्यति। उन्नतिरेव अवश्यं भविष्यति। ये अनुसन्धातारः विद्यन्ते विद्यार्थिनः अत्र शृण्वन्ति जेपि कनिष्ठाः अध्यापकाः सर्वेषां कृते एकं भाषणम् उपादेयं भवति। अस्माकं जीवने एकमेव लक्ष्यं तत्तु अध्ययनम् अध्यापनं च शिक्षणं लर्निंग अर्जनम् एव जीवन व्यापिनी एका प्रक्रिया भवति। लर्निंग इज ए लाइफ लॉन्ग प्रोसेस। महादेव पाण्डेय महोदयानां कृतयः सन्ति तासां कृतीनां विषये यदा शशिकान्त महोदयाः द्विवेदी महोदयाः कथयिष्यन्ति तस्मिन् समये सर्वे किमपि नूतनं तथ्यम् एव ज्ञातुं प्रभविष्यामः। तेन अस्माकम् आनन्दः भविष्यति। वयम् अस्माकम् इदं यत् लक्ष्यम् अस्ति यत् वान् फ्यूचर संस्कृत संपन्नं संस्कृत माध्यमेन वा संस्कृत समृद्धम् एकं राष्ट्रस्य निर्माणम् अस्माकमेव भवति। तस्य लक्ष्यस्य आभिमुख्यस्य अवश्यमेव परिपूर्तिष्यति। यतः पाण्डेय सदृशाः द्विवेदी सदृशाः तेषाम् अपि अन्ये अपि यथा विद्यन्ते तैः सदृशाः एव जनाः पंडिताः विद्वांसः अस्माकं सविधे विद्यन्ते। शशिकान्त द्विवेदी महोदयानां कृते अहं कृतज्ञतां विनिवेदयामि। तस्य कृते अपि शुभाकांक्षाः शुभाशीर्वादः। ते आधारा सृष्टा एव पाण्डेय महोदय अस्माकं महादेव पाण्डेय महोदयैः समृद्धा संजाता तस्या धारायाः विमोचनम् उद्घाटनम् एव कुर्वन्ति शशिकान्त द्विवेदी महोदयाः। अतः ते अभिनन्दनीयाः अभिवादनीयाः। ये अनुदातारः कनिष्ठाः वरिष्ठाः सर्वे विद्यन्ते। सर्वेषां कृते शुभाशयाः मम शुभाशंसाः शुभकामनाः कांक्षाः। सम्प्रति तु अस्माभिः पूर्णिमा महोत्सवः एव पालितः। सम्प्रति अद्य प्रभृति धर्ममास प्रारम्भः। कार्तिक मास धर्म मास रूपेण सर्वत्र ख्यातः। अतः धर्मस्य विजयः भविष्यति। धर्मस्य विजयः एव भविष्यति यदा यत् स्लोगान दत्तं सम्प्रति नायकैः वन अर्थ वन फैमिली वन फ्यूचर माता भूमि पुत्रोहम पृथिव्याः इति मनसः व्यापकता गमिष्यति। तदा हृदयस्य हृदयवत्ता गमिष्यति विशाल भविष्यति। तथा च पुनः वन फैमिली अर्थात परिवारः व्यासश्री परिवारः संस्कृत परिवारः परिवारः यमेव चेतना भविष्यति। तथा एकमेव लक्ष्यान् फ्यूचर तदेव लक्ष्यं भवति संस्कार संपन्नस्य निर्माणम् इति उक्त्वा पुनरेकवारं ज्येष्ठेभ्यः प्रणामं विनिवेद्य अस्माकं ये सहृदयाः बान्धवाः सन्ति ये युवानः भवन्तु कनिष्ठाः प्रवीणाः सर्वेभ्यः मम शुभकामनाः शुभाकांक्षाः शुभाशीर्वादं च विनिवेद्य विरमामि विस्तरात्। धन्यवादाः नमस्कारः। नमो नमः आचार्याः
वयं कृतकृत्याः भवताम् आशीर्वादेन भवताम् उत्साहेन प्रेरणया वयं समृद्धाः यथा भवन्तः उक्तवन्तः one earth one family and one future अर्थात वसुधैव कुटुम्बकम् संस्कृतस्य प्रचारार्थं संस्कृतस्य प्रसारार्थं वयं सर्वे कृतसङ्कल्पाः राष्ट्रनिर्माणं भवति अस्माकं लक्ष्यं यत्र यथा भवन्तः स्वतः प्रमाणं परतः प्रमाणं किराङ्गना यत्र गिरो गिरन्ति संस्कृतभाषायाः वैशिष्ट्यं संस्कृतभाषायाः समृद्धिं यथा भवन्तः अस्माकं समेषां समीपे उपस्थापितवन्तः मन्ये अत्र अस्माकं गवेषकाः उद्बुद्धाः भविष्यन्ति अनुप्रेरिताः भविष्यन्ति भाविनि काले ते संस्कृतस्य प्रचारार्थं प्रसारार्थं प्रयत्नशीलाः भविष्यन्ति इत्यत्र नास्ति संशयलेशः तर्हि व्यासश्री परिवार पक्षतः भवता कृताञ्जलिं विनिवेदयामि भवतां चरणकमलयोः नतिततिः विनिवेदयामि भवन्तः जानन्ति सर्वे अस्माकम् आचार्याः अस्माकं सभापतयः कार्यव्यस्ताः सन्ति तथापि अस्माकम् आमन्त्रणं स्वीकृत्य यथासमयं ते अद्य उपस्थिताः सन्तः अस्माकं कृते आशीर्वादपुरस्सरं विषयस्य उद्देश्यम् अस्माकं व्यासश्री परिवारस्य यत् लक्ष्यं तदेव संक्षेपेण अत्र उपस्थापितवन्तः इति हेतुः वयं सर्वे कृतज्ञाः भवतां चरणकमलयोः नतिततिः पुनः प्रणामाञ्जलिः विनिवेदयामि तर्हि इदानीं समयः सञ्जातः अद्य यः अस्माकम् आलोच्य विषयः वर्तते महादेवपाण्डेयानां कृतिषु गवेषणाधाराः एतद् विषयम् उपस्थापयितुं ये अस्माभिः सह संयोजिताः सन्ति अस्माकं समेषां परिचिताः विश्व हिन्दू विश्वविद्यालयस्य वैदिक दर्शन विभागस्य सहाचार्याः अर्थात् एसोसिएट प्रोफेसर रूपेण ये नियुक्ताः सन्ति शशिकान्त द्विवेदिनः ते अस्माकम् आमन्त्रणं स्वीकृत्य अद्य अत्र संयोजिताः सन्ति इदानीं ते तेषां विषयम् उपस्थापयन्ति इति आह्वयामि आचार्यः हरि ओम ध्वनि श्रूयते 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 आम श्रूयते श्रूयते गंगाधरं शशिकिशोरधरं त्रिलोकी रक्षाधरं निटिलचन्द्रधरं भस्मावधूलनधरं गिरिराजकन्या दिव्यावलोकनधरं वरदं प्रपद्ये काशीश्वरं सकलभक्तजनातिहारं विश्वेश्वरं प्रणतपालनभव्यभारं कामेश्वरं विजयदानविधानधीरं गौरीशं वरदहस्तधरं नमामः गङ्गोमाङ्गकलितं ललितं विशालं तं गलं गरलनीलगलं ललामं श्रीमुण्डमाल्यवलयोज्ज्वलमञ्जुलीलं लक्ष्मीश्वरार्चितपदाम्बुजमा भजामः सम्मान्याः सभाध्यक्षाः समुपस्थिताः विद्वांसः मित्रमणयः बुद्धेश्वर षड्गी महाशयाः गुरुकल्पाः आचार्याः हरे कृष्ण सत्पथिवर्याः अन्ये बहवः विद्वांसः अत्र समूहे समुपस्थिताः सन्ति तेषां कृते यथायथं प्रणामाञ्जलिं विनिवेद्य अद्य यथामति प्रदत्त अद्य यत् प्रदत्तं वर्तते तद्विषयम् आधारीकृत्य यत्किमपि अहं वच्मि वस्तुतः भारते तीर्थानामिव सकलानां विश्वानां प्रमुखं प्रतिष्ठास्थानं काशिकेन स्मर्यते अत्र काश्यामपि अजायन्त बहवः सुकवयः साहित्य निर्माता येषु साहित्य निर्माण विद्यते तमाम असौ विशेषः यदि मे शास्त्रान्तरेषु प्रतिष्ठा भूत्वा नर्तयन्ति भगवतीं संस्कृतां भारतीम् अधिरसनाम् श्रीहर्षस्यैव अत्र काश्यां बहूनां महामतीनां शास्त्रे कविपराकाष्ठाम् अधिरूढो बभूव येषां संख्या काष्णेन साम्प्रतं यावन्नास्ति विदिता किन्तु
तत्र महामहोपाध्याय गंगाधर, महामहोपाध्याय रामावतार शर्माणश्च तेषां प्रकाशिते काव्ये सन्ति सुप्रथित यशसः। एवं विधेषु अनेकेषु महत्सु पंडित श्री महादेव शास्त्रिणः आयासन्। एते महोदयाः काशी हिंदू विश्वविद्यालयस्य सेवा कार्यरतः निवृत्त्यः लब्धसंयुक्ताः। पश्चात् काशी पीठाधीश्वर जगद्गुरु शंकराचार्य पदे प्रतिष्ठिताः आसन्। एतेषां शास्त्रप्रौढिर् एतेषां परहस्तेषु शिष्येषु निबंधेषु च दृश्यते। एवं कविकर्मण्यपि इमे नितान्तं प्रौढा विरचिता अनेक संदर्भाश्चासन्। दिगंत विश्रांत यशसाः एते। कालक्रमेण तत्र काश्याः या विद्वत् परंपरा वर्तते तत्तु यत् मया अधीतं यत् प्राप्तं तत्र पंडित राजाराम शास्त्रीवर्य, गोपाल लाल जी नागरवर्याः, भूदेव शास्त्री, CIE महाशयाः, राखलदास न्यायरत्न वर्याः, कैलाशचंद्र शिरोमणि भट्टाचार्याः, भीको दीक्षित लोलेः, पंडित सूर्यनाथ त्रिपाठी वर्याः, पंडित सरयू प्रसाद द्विवेदी वर्य, पंडित बालशास्त्रिणः, पंडित धर्मदत्त झा बच्चा झा महाशयाः, कृपा कृष्णा जानी महाशयाः, सीताराम शास्त्रिणः, जी दीक्षितः, तात्या शास्त्रीवर्याः, स्वामी राम शास्त्रीवर्याः, दामोदर शास्त्रीवर्याः, महामहोपाध्याय शिवकुमार शास्त्रिणः, साक्षात् शिवस्य अवतार होता है। एते समय विद्वांसः जयदेव मिश्रवर्याः, जयदेवाश्रम स्वामीवर्याः, गुरुनारायण मिश्रवर्याः, अन्ये अंबिकादत्त शास्त्रीवर्याः, तत्र व्यासोऽपि अत्रैव आसन्। रघुशास्त्रिणः, दुर्गा प्रसाद द्विवेदी वर्याः, गौतम ज्योतिषी भटुकनाथ्याः, मेघनाथ मीमांसकः, चंडी प्रसाद देवनारायण त्रिपाठी वर्याः, जानकी लाल नागर वर्याः, गोविंद पाठक वर्याः, पंचानन तर्करत्नारि वर्याः, सीताराम केलकर महाशयाः, मिश्र महाशयाः, लक्ष्मण शास्त्री तैलंग वर्याः, सभापति शर्मोपाध्याय वर्याः, काली प्रसाद शास्त्री वर्याः, गिरिधर शर्म चतुर्वेदी वर्याः, गणेश दीक्षित दाऊ भट्ट महाशयाः, ताराचरण भट्टाचार्य महाशयाः, रामाचार्य पाठक वर्याः, भालचंद्र शास्त्री भानवल्ली वर्याः, एवं नारायण शास्त्री खिस्ते वर्या एवं अनेकेषां हरिराम शास्त्री शुक्लवर्या, नैयायिकाः चंद्रदेव रामनाथ व्यास महाशयाः, अन्ये बहवः विद्वांसः तत्र इति द्रष्टुं शक्यन्ते। तत्र बहूनि तत्र नामानि। एतादृशान् यान् विदुषः आश्रित्य काशी लब्धात्मा लाभः संतिष्ठते तेषु सर्वेषु विषयेषु प्रतिष्ठितः परमपाण्डित्याः पूर्वाश्रमे सर्वतंत्र कवितार्किक चक्रवर्त्युपाधि विभूषिताः श्रीमन् महादेव शास्त्रीपादाः, पुरी आश्रमे श्रीमद् ऊर्ध्वाम नायक काशी पीठाधीश्वर श्री शंकराचार्य मन महेश्वरानंद सरस्वती त्रिपाधि विभूषिताः परिगृहीत विद्यालोभिर्वा न स्मर्यते स्म। एतेषां परिचये वाराणस्यां पार्श्वे समीपाभिधः प्रान्तः, तत्रास्ति चान्दपत्रालयस्थः अहलया नाम ग्रामः। एतस्मिन्नेव ग्रामे सन्ति स्म श्रीमन्तः अंबिकादत्त पाण्डेयाः। आसीच्च पत्नी श्रीमती सुमित्रा देवी। देवी इयं प्रासूत् श्रीमन् महादेव पाण्डेयः, श्री चंद्रभूषण पाण्डेयः, श्री चंद्रचूडेयः, श्री चंद्रशेखर पाण्डेयः, श्री बच्चन पाण्डेयः, श्री सुरेश पाण्डेयः इति नामकान् षट्पुत्रान् एकाञ्च कन्याम्। उक्तं चैतद् आचार्य चरणैरेव स्वकीये भारत शतके अलिलायम जन्मा
ब्रजित रसयुग क्रोचनी रेशमार्गः सौमित्रिः काशीवासी शतक सुमनसाम अंबिका दत्त सूनुः श्री विश्वेश प्रसादोपनत कवि कृति प्राधिभश्चार्य शक्ति प्रालंबम मंजुली शून्यति तदुरः श्री महादेव शर्मा एवं अस्य जन्मकालः येषां सर्वेषाम् अग्रजः सुनामधन्यः महादेव पाण्डेयः 1951 तमे वैक्रमाब्दे वैशाख मासे अस्य शुक्लनवम्यां रविवासरे प्रादुर्बभूव। गीता आयासेनापि मया एतदीया जन्मकुण्डली यद्यापि नासादिता तथापि श्री स्वामिमुखादेव पितृमुखात् आगतात् ज्ञातं यत् महोच्चराशि स्थितस्य ग्रहत्रयस्य मध्ये शनैः स्थानं आसीत्। बाल्यकालः प्रारम्भिकः अध्ययनं च अनन्तरं किमपि प्रचलति। बाल्यकाले एतेषां तत्र बहु अयं बालोचितक्रीडाभिः पित्रोः मनः हरन् कतिचित् वर्षाणि यापयित्वा पितुराज्ञया शुभे मुहूर्ते अध्ययनार्थं प्राथमिकपाठशालायां प्रवेशम् अलभत्। तत्र प्रधानाध्यापकः श्रीनारायणः अस्य बालस्य असामान्यां प्रतिभावलोक्य विस्मितो अभूत्। वर्षमेकं तत्र अधीत्य गणितादिषु पर्याप्तयोग्यताम् अग्रहीत्। संस्कृताभिज्ञम् एनं चिकीर्षुः श्रीपितृचरणः कतिचित् वर्षाणि स्वयमेव पाणिनि व्याकरणम् अध्यापयत्। पश्चादयं पण्डितां भवति विचार्य पठितुम् एनं काशीं प्रेषयत्। ततश्च पितुराज्ञया 12 वर्षीयोऽयं बालः 1963 वैक्रमाब्दे दैवभाषाध्ययनार्थं काशीम् आगतः। पितृचरणान् परित्यज्य एकाकी एव एतस्ततः परिभ्रमन् कुत्रचित् वासं लभमानोऽयं यावत् कामपि मनसि धत्ते तावदेव भगवतः शिवस्य अनुग्रहेण श्री शिवशास्त्री संचालितायां काशी स्थित नगवा क्षेत्रस्थायां सा वेदपाठशालायां वासम् अलभत्। आसीत् तदा श्री पंडित गोविंद पाण्डेयः अध्यक्ष महोदयेन व्यवस्थी बालये स महता परिश्रमेण अध्ययनं प्रारभत। एवं शास्त्री परीक्षायाम् अपि पुनः गुरुपरंपरा एतेषां यत्र आसीत् तत्र सर्वप्रथमं साहित्यशास्त्रं तदानीन्तन हिन्दू विश्वविद्यालयीय संस्कृत महाविद्यालय साहित्याध्यापकेभ्यः प्रवर्तमेभ्यः गुरुवरेभ्यः पंडित श्री चंद्र शर्मेभ्यः सम्यक् अध्यगीष्टः। तथा च तत्र पंडित राम कुबेर मालवीय अभिनंदन ग्रंथे श्री मालवीय मुखपद्म सुगीत कीर्तनथा समुल्लसित चंद्रधरो गुरुर्यः छात्रेभ्य इंदुरी मननं महद्यो विद्योद्भटे बुधगणे तिलकी बभूव। तर्के महामुनिकणाद समस्त काव्ये माघः पतंजलि समः तत्वशास्त्रे श्री कपिलोऽखिल दर्शने स एकोऽवतारैव पंडित पंचकस्य इत्यादि माध्यमेन पुनः तत्र अग्रेपि मिलति। तत्र तदनन्तरं सार्थ महारथीभ्यः महामहोपाध्यायः पंडित जयदेव मिश्रपादेभ्यः व्याकरणशास्त्रस्य दुरधिगमान् समस्त प्रौढग्रन्थान् अधीत्य महतीं विपत्तिम् आसात्। प्राच्यप्रतीच्यो भयविद्या अवतारेभ्यः महामहोपाध्याय श्री रामावतार शर्मेभ्यः साहित्यस्यापि अध्ययनं समासादितम्।
श्रीमद् अम्बादत्त शास्त्रीपादेभ्यः न्याय वेदांत दर्शनानि सम्यक् अध्यक्षीष्ट महोपाध्याय पंडित चिन्नस्वामी पादाः पूर्वमीमांसायाम् एनम् अधिगत रहस्यम् अकार्षुः इत्थं साकल्येन विविधगमान् सम्यक् आचार्यवर्येभ्यः सम्यक् अधीत्य अध्ययनकाल एव स्वसति तच्चिन्तनादि न अवरजांश्च कौशलेनाध्याप्य शास्त्रेषु महतीं प्रौढिम् आसादयत्। शिष्य परंपरा एभिर् तत्र ईशदत्त पाण्डेय कवित्व विद्याश्च विचक्षणतां संदधन् महत्त्वं वेदे पुनः जानकी वल्लभ शास्त्रीवर्य हिंदी संस्कृतयोर उभयोर तेषां गतिः आसीत्। मुजफ्फरपुरे सह वासुदेव जनार्दन गोस्वामी द्वितीयं भावं बिभर्ति पट्टाभिराम शास्त्रिणः बाल संस्कृत विश्वविद्यालय नैक विभागाध्यक्षतां बिभ्राणा विद्यन्ते। तत्र पंडित रामनाथ दीक्षित काशीन्दु विश्वविद्यालय संस्कृत विश्वविद्यालय प्राध्यापकाः वेद विभागाध्यक्षाः सन्ति। डॉक्टर प्रेमलता शर्मा संगीत कला शास्त्र विभागाध्यक्षा आसन्। डॉक्टर रामनरेश वर्मा हिंदी विभागे प्रवाचक पदे काशी हिंदू विश्वविद्यालये आसन्। डॉक्टर रामजी उपाध्यायाः पंडित विश्वनाथ त्रिपाठिनश्चेत्येवं विधा अन्येऽपि बहवः विद्वांसः आङ्ग्लविद्यालयेषु विभागाध्यक्षतां निर्वाहयन्ति स्म। पंडित रामानुज ओझा महोदयाः बिरला संस्कृत महाविद्यालये प्राचार्याः आसन्। शंकर शुक्ल महाशयाः अन्ये बहवः तत्र जगन्नाथ पाठक महोदयः डॉक्टर रेवा प्रसाद द्विवेदी वर्याः पुनः श्रीनाथ शर्मवर्याः रतिनाथ झा महाशयाः राममूर्ति त्रिपाठी वर्याः हजारी प्रसाद दीना डॉक्टर राजवली पांडेयाः नंद दुलारे वाकिनः विश्वंभर शरण पाठकाश्च एते सर्वे तत्र एतेषां तत्र चतस्रो दिशः शोधौ वलिम्ना प्रकाश्यन्ते। तेऽपि विद्वत्सराः श्रीमच्चरणयोः समस्थायाः महत्या साहित्यदर्शनादिशास्त्रेषु गंभीरां चर्चां कुर्वन्तः महान्तः लाभम् अलभन्तः। न केवलम् एव प्रत्युत विविधेषु शास्त्रेषु भूयांशः अनुदितवश्छात्राः स्वकीयं शोधकार्ये साधयितुं प्रायतः तथा च बहिष्ठाः अपि अनेके वरिष्ठाः विद्वांसः तेषां सम्मुखे आगत्य एतेषां यत् शिष्य परंपरा आसीत् तत्तु समस्तेऽस्मिन् भारते एतेषां महोदयानां विशाला शिष्य परंपरा श्री स्वगुरु गौरव पताकाम् उद्धुनानाः विराजते। शिष्य वात्सल्यम् अपि एतेषां शिष्यजनेषु महत्तमं वात्सल्यम् आसीत्। एतेषाम् अभिनन्दनग्रन्थे डॉक्टर रेवा प्रसाद द्विवेदिना लिखितः शिष्यजन वात्सल्यम् इति लेखः श्रीमतां वात्सल्यरसं सम्यक् प्रकटति। एतेषां वैदुष्य विषये पूर्वोक्त शिष्यं तत्र केचन तत्र कथयन्ति तत्र अभिनंदन ग्रंथे साहित्ये सुखाद वस्तुनि दृढ़ न्याय ग्रह ग्रंथिले तर्के वा मयि सम विधातरिस्मं लीलायते भारती इति
एतेषां ग्रन्थानां या संख्या अस्ति तत्तु प्रकाशितम् आसीत् तत्र कृतिरूपेण पितृपादानां तेषां समेषां ग्रन्थानां प्रकाशित अप्रकाशित ग्रन्थानां तत्तु वृद्धावस्थायां तत्तु पितृपादानां सम्मुखे ते दत्तवन्तः अध्ययनवेलायां ये ग्रन्थाः तान् अपि तत्र प्रकाशिताः काशी हिन्दू विश्वविद्यालयतः एतत् पुस्तकस्य प्रकाशनम् आसीत्। तत्र किं ग्रन्थम् आसीत् तत्तु भारतशतक विक्रमपराक्रमं ख्यातिवादः ग्रामटिका पद्यावली शार्दूलस्तवः विजयस्तोत्रं यत्तु मया मङ्गलाङ्कृतं तत् विश्वनाथमङ्गलस्तोत्रमपि तैः कृतं। सिद्धसरस्वतीस्तोत्रं नर्मदाष्टकं सिद्धसरजूस्तोत्रं गंगाष्टकं संकटमोचन हनुमत्स्तोत्रं नादिः भजनावली योगतरङ्गिणी काश्चन अमरभारती पत्रिकायां काश्चन च हस्तलिखितापि तत्र आसीत् तेषामपि प्रकाशनं तत्र जातं। हेमन्तमरुतुर्नते अमरभारती मध्ये अस्ति तत्वोपदेशः जागरति नित्यं वधू दोषा अशेषान् सनः वस्तुतः हस्तिमुखम् अस्तु वह श्री महात्मा किंजल कियति मान्यो हि मान्यागमः के तत्र समस्या पूरिता। एतेषां प्रहेलिकात्मकोऽपि एकः श्लोकः आसीत् तत्र प्रशस्तयः शुभावचांसि अपि एतेषां तत्र आध्यात्मिकोत्थानमण्डलः श्री जीवन दत्त ब्रह्मचारी प्रशस्ति मुरलीधर पांडेय शोध निबंध संसदम इत्यादि रूपेण सांख्य रहस्य शुभा संसदम स्वामी कर्पात्र स्वामीनां प्रशस्तिः वेदांत संज्ञावली इति ग्रंथे प्रस्तावना कमलापति त्रिपाठिनां प्रशस्ति तुलसीदास प्रशस्ति इत्यादि अनेकानि प्रशस्तयः तत्र प्राप्तानि। आधुनिक कार्यकलापे लोकसंग्राहिका बिरला एव प्राचीन परिपाटी विद्वत्सु वर्तते। अस्यामपि प्रगुण आसन्। तेषां प्रधानसम्पादकत्वेन सम्पादितानि पत्राणि बहूनि सन्ति। तेषु प्रधानभूतानि पंडितपत्रिका ज्योतिष्मती भारतश्री संस्कृतरत्नाकरः सिद्धान्तः सम्पादितासु आसु पत्रिका सर्वत्रैव समसामयिकाः गवेषणापूर्णाः विचारप्रधानाश्च अमीषां लेखाः ते सूचना दीयते। बहूनि तत्र प्रकाशितानि तेषां तत्र संकलनम् अपि तत्र ग्रन्थे कृतम् आसीत्। तत्र पंडितपत्रिकायाः स्वरूपम् अस्माकं संस्कृतसमाजः इत्यादि शीर्षकेन परीक्षा यथा राजा तथा प्रजा अध्यापक सत्याग्रह पाठ्यपुस्तकानि अध्यापक संघः राजहंसः अनेकानि तत्र बहूनि बहुकालपर्यन्तं तेषां तत्र यावत् प्राप्तं तत्तु तत्र नियोजितं ग्रन्थे वर्तते। पुनः कतिपय ग्रन्थानां टीकापि श्रीमद्भि कृता प्रकाशिता अपि आसीत्। सलोचन टीकस्य ध्वन्यालोकस्य दिव्या व्याख्या प्रकाशिता वर्तते। काशीराजस्य गुरोः काष्ठजिह्वा स्वामी कृतस्य उदासीन स्तोत्रस्य व्याख्यापि प्रकाशिता वर्तते। ब्राह्मण हरिश्चन्द्रोपाख्यानस्य संस्कृत व्याख्यापि गीता व्याख्या अपूर्णा अस्ति। तत्तु न प्राप्तम् अतएव अमुद्रिता एव आसीत् कदाचित् अस्मिन्। तत्र ख्यातिवादः
तत्र प्रमुखं एतेषां ग्रन्थेषु यत् मुख्यं विभवति तत्तु भारतशतकं वर्तते। भारतशतके प्रायः भारतस्य या दुर्दशा आसीत् तत्र अस्याः रचना प्रायः तत्र एतत्तु खण्डकाव्यम् अस्ति। तत्र भारतशब्दस्य कः अर्थः, भारतशब्देन किं पुराणम् आश्रित्य तत्र भारतं नाम देशः इत्यादि रूपेण तत्र मत्स्यपुराणे अन्यपुराणेपि अस्ति। तत्र भारतशब्दस्य निर्वचनं तेन तत्र कृतं। पुनः शतकेऽस्मिन् तत्र शब्दपरिपाकः, अलङ्कारनिवेशः, प्रतीयमानस्य निवेशस्तथा वर्तते। तत्र विचारयिष्यामः यदि समयः मिलिष्यति। अत्र भारतशतके विशेषः यद्यत् यदा अमरूकशतकादीनि शृङ्गारादि भागमात्रं यावत् सीमितानि, तदा भारतशतकमिदं राष्ट्रस्य स्वातन्त्र्ययुद्धं तात्कालिकीस्तास्थाघटनाश्च आदाय तथैव संरम्भेण निर्मितम् इति अहं मन्ये। केचित् तत्र विद्वांसः तत्र प्रायः ईश्वरस्तुत्यादिभिः स्वकीयां वाणीं पुनन्तः केचित् यथा स्वयमेव परोक्षं केचिदीयुर्निजनुतिविषयं केवलं मुक्तिसिद्ध्यै प्रात्यक्षं चैकमन्ये कवनसमुचितं मुक्तिलाभार्थमापुः। विद्वांसो वस्तुतस्तु प्रवचनरचना चारुचातुर्ययोग्यं स्वं देशं जन्मभूमिं मति कलबलैः सर्वथा संत्रयन्ते। पुनः अत्र केचन श्लोकाः मया स्मर्यते। तत्र प्रसास्य यथा यस्मादेते प्रसूता विविधतनवृतो येन जीवन्ति भूताः यस्मिन् गच्छन्ति चैत्यं समधिकगुरुता यत्र मातुः पितुश्च विश्वं सर्वं बिभर्ति प्रकृतिरयमथो पुरुषश्च स्वतन्त्रो देशं तं वा परेशं सुरवर झरणी सुन्दरं कीर्तयामः। अत्र अस्मिन् शतके तत्र अनुप्रासानामपि तत्र बहूनि उदाहरणानि तत्र यथा छेकानुप्रासस्य पर्जन्यो यस्य जन्यं धृतमनलहुतं लिप्सतेऽभीष्टपृष्ट्यै शुद्धं सम्मुग्धदुग्धं रचयति रुचिरां सत्त्वसम्पत्तिवृत्तम् आयुर्भुक्तं समानां सतिमिह तनुते भस्माज्यं प्रजानां सानन्दं वर्गदास्तां प्रतिदिश मतुलं धैनुकं भारते तत्। एवं पूर्णा चार्वाकचर्चा इत्यादिकं पुनः पूर्णा प्राची प्रतीची पृथुरसुरचिरो शेषविद्या निधानम् इत्यादि रूपेण तत्र चन्द्राज्वलित विमललसत् वर्ति दीप्यत् पितानस्वाध्यायाचार्यसौधा कर किरणगणा श्लिष्ट सर्वांगगौरं मलालालामं विकसित पटला पाटलामोहस् मौचानं भारतीयं हरति निशं हृदां प्राणिनां चक्रवालं। पुनः आलोलां कुन्तलालिं गलमनुगलितां व्यूहयत्थं मलीनां व्याधुन्मानं शटाग्रं विगपमनिशं तीव्रयन्ती महोग्रा मुच्यन्ती चन्द्रहासं कलवलनिकरे सैरभीं मृदुमती त्राक् श्रीशक्तिर्भारतेऽस्मिन् नरि विजया वस्तुतः सा विरस्तु। एतत्तु मङ्गलपद्यम् अस्ति। अस्य
ग्रन्थस्य भारतशतक ग्रन्थस्य एवमेव अत्र बहुविध अनुप्रासेण तत्र भूषितोऽयं ग्रन्थः। पुनः न केवलम् अनुप्रासः अपि तु मालोपमापि द्रष्टुं धर्मलुप्ता मालोपमा यथा सुक्तीनां मुक्तकैव त्रिदश सरि विव स्रोतसां निर्मलानां चौधरी धारेव हृद्या सर समुनसां वज्रकाष्ठभि रश्मीनां मैनवानाम् अमृत विपुल ते वास्ति सम्मा सभानां प्राचीनां दिव्यधामा दृढत मपहिमा संस्कृतिर्भारतीया अतः धर्मोपादानानुपादानायां क्वचित् धर्मलुप्ता क्वचित् पूर्णास्ति सुक्ति मुक्तिकेव इत्थं धर्मलुप्ता औज्ज्वल्यादि धर्मस्य एवं वाचकलुप्तापि हंसायन्ते जकाका मलिन सहजयुजः केसरीयन्ति कौलाः बाष्पायन्तः पुरुषतनुभृतो सर्वतो रुद्धचेष्टा सामाज वीणयन्ति इत्यादि रूपेण तत्र बहूनि मलिन सहयुजा काका हंसायन्ते इत्यत्र कर्तुं क्यंसलोपश्च पाणिनिसूत्रेण हंसैव प्रतिपदाचारा तेश्च युक्तात् तत्र हंसायन्ते इति पदम् उत्पन्नम्। एवमेव तत्र बहूनि तत्र पद्यानि रूपकम् अपि अत्र काव्येषु एतेषां काव्येषु कृष्णा कूपार नीरव्रज जनित महा वृष्टिसंभार शोभा केदारा भो शत शत भरिता सस्य संपाद दक्षः बल्ली माला ललाम द्रुम बलय लसन मांस लस्यामल श्री लोकानां दर्शनीयः कृषक जनहितो भारत काम्भो धरोऽयम्। एवमेव तत्र बहूनि तत्र पद्यानि तत्र सन्ति। पुनः अग्रे एका ग्रामटिका अपि तेन प्रायः पूर्णतां न प्राप्ता, परन्तु ग्रामटिका अपि निर्मिता आसीत्। तस्यापि सङ्ग्रहणं तत्र कृतं वर्तते। पुनः दर्शनपरकम् एकं काव्यमपि आसीत्। शार्दूलस्तवे पञ्चप्रकारेण शिवोपासनापि वर्तते। तत्र तेन तत्र कृता वर्तते। अव्ययपुरुषरूपेण अक्षरपुरुषरूपेण विश्वात्मरूपेण मनुष्याकाररूपेण आराधना तत्र तैः प्रतिपादिता। तत्र अव्ययपुरुषरूपेण यथा तत्र लोकानुग्रहकातरं धरते ज्योतिः परं साङ्करं येन दातुमपि द्विजशिशुः गोमायुवृद्धं क्षितः प्रत्युग्रासमुपागतः पृथिवनं प्राप्तः सोऽयं श्रीकरुणार्णवो विवृणुतां मृत्युञ्जयाम्। अनेन प्रकारेण तत्र बहूनि शार्दूलस्तवे श्लोकानि तत्र निर्मितानि। पुनः एतेषाम् एकामेव रचनां यथा तत्र भारतशतकम् अस्ति तथा अन्येपि ये रचना सर्वा रचना तत्र बहूनां श्लोकानां तत्र सङ्ग्रहं तत्र कृतं। वस्तुतः पुस्तकं तु प्रकाशितम् अस्ति, परन्तु मत्पार्श्वे प्रकाशनवेलायां तत्र पाण्डुलिप्यां मया उद्घाट्य पठिष्यामि, अत एव न मिलति। पुस्तकं तु इतस्ततः तत्र प्रक्षिप्तं कुत्र स्थापितं तत्र सफाई इत्यादिकं भवति, अत एव गृहस्य अत एव न मिलति। दिनद्वयात् पूर्वं तत्र सूचितं, परन्तु दिनद्वयं यावत् तत्र काश्याम्, अत एव मया न प्राप्तं। तत्र प्रकोष्ठेऽपि नासीत् कदाचित्, तत्र
आपणे गत्वा तत्र क्रेतुं शक्यते, परन्तु न गतम्। एवमेव तत्र बहूनि पद्यानि तत्र ग्रामटिका माध्यमेन पुनः बहूनि दर्शनपद्यानि अपि तैः विरचितानि, तत्तु प्रकाशितानि अपि। पुनः एतेषां तत्र संग्रहणं न केवलं दर्शनशास्त्रे अपि तु साहित्यशास्त्रे एतेषां समेषां वस्तुतः एतेषां नियोजनं तु दर्शने आसीत्, परन्तु प्रायः तैः साहित्यादि न्यायादि व्याकरणादि शास्त्रेषु पुनः दर्शनार्थेषु अपि एतेषाम् अप्रतिहतिगतयः सन्ति। अतः एव सर्वे ये विद्वांसः सन्ति, ये वृद्धाः विद्वांसः, प्रायः युवानस्य तत्र तस्मिन् समये पितृपादाः यदा आसन् तत्र अध्ययनकाले, तदा तस्मिन् समये तेषां पार्श्वे समेषां छात्राणां गतिः न भवति। प्रायः ये वृद्धाः अध्यापकाः तत्र उपविश्य पुस्तकम् उद्घाट्य पठितुमत्र तेषां सम्मुखे। अतः एव तत्र परन्तु तत्र तेषां महती कृपा आसीत्। पितृपादानां ते यत्र कुत्र तत्र काठिन्यम् अनुभवन्ति, यत्र कुत्रापि शास्त्रे ते तत्र पार्श्वे गत्वा एव तैः समाधानम् एकवाक्येनैव तत्र समाधानं भवति। पुनः ते तत्र गत्वा पाठयन्ति इत्यादिकं तत्र बहुवारं तैः मया श्रुतम्। एतेषां तत्र चर्चा पुनः एतेषां एकः अद्यैव प्रातः संस्मरणं पितृमुखादेव मया श्रुतम्। उक्तम् एतेषां तत्र शिवे स्वप्ने शिवोऽपि आगच्छति, तत्र सम्पूर्णं शब्दं शृणोति। तत्र खणाउ खट्पटी यत् अस्ति तस्यापि शिवस्य सः अनुभवति। एषः महा साक्षात् शिवरूपः कदाचित् कथं शक्यते, तत्तु आगत्य तत्र स्वप्ने एवं यत् चिन्तितं भवद्भिः तत्तु जातम् इति उक्त्वा ते पुनः तत्र ध्वनिं तत्र पदस्य एतादृशं तत्र आसीत्। तत्र शास्त्रे गहन तत्र वस्तुतः तैः बहु ग्रन्थानां रचनं, परन्तु तत्र ये जनाः सन्ति अध्यापकाः ते प्रायः तेषां पार्श्वे गत्वा अध्ययनं कुर्वन्ति तस्मिन् समये। अतः एव समयाभावात् कदाचित् बहूनि ग्रन्थानि न कृतवन्तः इत्यहं मन्ये। इत्यहं मन्ये बहु कालं मया उक्तम्। एतेषां चरितानां तत्तु यथा कालिदासेन पुरुषनिसागरं क्व सूर्यप्रभो वंशः क्व चाल्पि विषयामति, तद्वत् मयापि या मया तत्र अध्ययनं कृतम् एकदिनानन्तरमेव तस्यैव अत्र उपस्थापनं कृतम्। अत्र बहु गवेषणायाः तत्र आधारः वर्तते। ये साहित्ये सन्ति तेपि, ये दर्शने सन्ति तेपि अस्ति, ये वैयाकरणे इतिभूरि परिश्रमाः सन्ति तेषां कृतेपि एतेषां काव्ये तत्र अध्ययनस्य आवश्यकता अस्ति। अतः एव समेषां कृते संस्कृतसमाजस्य कृते उपकाराय भविष्यति यदि एतेषां ग्रन्थानाम् अध्ययनं कृत्वा प्रकाशनं तु जातं। तत्र ग्रन्थस्य अद्यावधि यत् मया प्राप्तं, पुनः गृहे यत् स्थापितं पितृभिः तत्तु यत् प्राप्तं, पुनः तत्र एका हिन्द्यामपि तेषां रचना आसीत्। तत्र तस्य प्रकाशनमपि जातं। पुनः तत्र गीतरूपेण तस्य भिन्न लय ताल छन्दसा निर्मितं सा गीतिः तत्र प्रकाशिता वर्तते। हिन्द्यामपि तैः कृतवन्तः। गद्यभाषायामपि ग्रामटिका निर्माय तत्र पद्येपि तत्र तु शतकद्वयं तत्र बहु महत्वपूर्णं। पुनः दर्शनशास्त्रे तत्र दर्शनपद्यानि अपि प्रकाशितानि सन्ति इति इत्यहं मन्ये। बहु विस्तरेण तत्र मया यद् विचारितं, यत् अध्ययनं कृतं तत् मया उक्तम्। अन्येषाम् अपि तत्र अवसरः मिलिष्यति चेत् तर्हि कदाचित्
अस्य उद्घाटनम् अग्रेपि भविष्यति। अत्र काश्यां ये पंडिताः तत्र उक्तवन्तः, तत्र षडङ्गी महाशयेन यत्र काश्यां ये सन्ति तत्र बहवः विद्वांसः, तेषां समेषां परिचयः तत्तु भवितुं न शक्नोति। बहु अध्ययनानन्तरं तदहं तत्र नामोल्लेखः केवलं कृतं मया अत्र यत् पूर्वं। पुनः यत् पश्चात् सम्प्रति ये सन्ति तेषामपि समेषां तत्र तत्र किम् आजादि अनन्तरं ये सन्ति तत्र बहवः तत्र सन्ति, तेषां समेषां तत्र अध्ययनं करणीयं। पुनः तेषां तत्र कुत्र काव्यानि सन्ति, कुत्र प्रकाशितानि सन्ति, तेषां यत्र केनापि PhD इत्यादिकं कृतं चेत् तर्हि भवितुं शक्नोति। गृहे गृहे यत्र पाण्डित्यं वर्तते समेषां तत्र महाकाव्यादिरचना कर्तुं समर्थाः सन्ति, परन्तु केषाञ्चित् तत्र पुस्तकरूपेण प्राप्तं, केषाञ्चित् न मिलति। अतः एव यथा कालिकाप्रसादशुक्लवर्याः सन्ति तेषां महाकाव्यमपि अस्ति, अन्येषां तत्र बहूनां तत्र महाकाव्यं तत्र लब्धुं शक्यते। तैः तत्र बहु परिश्रमेण तदानीन्तनकाले तत् साहित्यं विरचितं। सम्प्रति अध्ययन वेलायां ये अध्येतारः सन्ति कदाचित् ते करिष्यन्ति चेत् तर्हि पुनः उपकाराय भविष्यति। ये काशिकेयाः सन्ति ते तु करिष्यन्ति, परन्तु ये काशिकेयाः न सन्ति तैः अपि कर्तुं शक्नुवन्ति इत्यहं मन्ये। अस्तु, नमो नमः। धन्यवादाः आचार्याः। भवन्तः महादेवपाण्डेयानां विषये अत्र आलोचनं कृतवन्तः। तेषां परिचयः, तेषां कृतिविषये, तेषां गुरुविषये, पुनश्च तेषां जन्म कदा अभवत्, कुत्र अभवत्, अस्मिन् विषये भवन्तः सर्वम् आलोचितवन्तः। पुनश्च काश्याः मनीषाः सर्वत्र विद्यन्ते एव। काश्यां ये तावत् अध्ययनं कृतवन्तः ते सर्वे कथं भारतवर्षे तत्र वैदिष्यं प्रदर्शयन्ति अस्मिन् विषये भवन्तः सम्यक् उपस्थापितवन्तः। सुदीर्घा सूची भवद्भिः प्रदत्ता। ये तावत् काश्याम् अधीतवन्तः, पाण्डित्यम् अर्जनं कृतवन्तः, तेषां विषये भवन्तः सम्यक् उपस्थापितवन्तः। पुनश्च अस्माकम् अद्य यः आलोच्य विषयः आसीत् महादेवपाण्डेयः, तेषां जाः कृतयः आसन् ते ताः सर्वाः कृतयः पुस्तकाकारेण प्रकाशिताः सन्ति। भवन्तः उक्तवन्तः तेषां कृतिषु भारतशतकं भवति अन्यतमा। तत्र भारतवर्षस्य का स्थितिः आसीत्, भारतवर्षस्य का दुर्दशा आसीत्, अस्मिन् विषये तत्र सर्वं वर्णितमस्ति। पुनश्च भारतशब्दस्य निर्वचनं तत्र कविना कथं प्रदत्तम्, अस्मिन् विषये भवन्तः आलोचितवन्तः। पुनश्च विजयस्तोत्रं, नर्मदाष्टकं, रामस्तुतिः, जोगतरङ्गिणी, शार्दूलस्तव, एवं प्रकारेण बह्व्यः कृतयः कवीनां वर्तते, भवन्तः आलोचितवन्तः। अस्मिन् विषये छात्राः गवेषणां कर्तुं प्रभवेयुः। तत्र भारताष्टकं, भारतशतकम्, अस्मिन् विषये तत्र आलङ्कारिक अलङ्कार चर्चा विषये अपि छात्राः वा अलङ्कारदृष्ट्या भारतशतकम् एवं प्रकारेण तत्र छात्राः गवेषणां कर्तुं पारयिष्यन्ति इति भवन्तः यथा उक्तवन्तः। मन्ये अस्माकं समेषाम् अत्र ये संयोजिताः सन्ति गवेषकाः तेषां कृते महान् उपकाराय भविष्यति। पुनश्च भवन्तः तेषां अन्यान्य याः कृतयः सन्ति तस्मिन् विषये अपि सम्यक् आलोचितवन्तः इति हेतु व्यासश्री परिवारपक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। अत्र ये अस्माभिः सह संयोजिताः सन्ति भवन्तः जानन्ति अत्र
केन्द्रीय संस्कृत विश्वविद्यालयात् तिरुपतितः अस्माभिः सह संयोजिताः सन्ति श्रीललिताराणी महोदयाः, तत्र सुनेली देई महोदयाः, गंगाधर मेहर विश्वविद्यालयतः संयोजिताः सन्ति। अस्माकं बहवः शोधछात्राः गवेषकाः संयोजिताः सन्ति। गतिकृष्ण पाणिग्राही महोदयाः मम कनिष्ठ भ्रातृकल्पाः संयोजिताः सन्ति। हरिश्चंद्र होत्रिपादाः अस्माभिः सह संयोजिताः सन्ति। कुलदीप कुमार महोदयाः दिल्लीतः संयोजिताः सन्ति। पुनश्च अस्माकं संस्कृत एक्सप्रेस रूपेण विख्याताः सत्यनारायण आचार्याः, प्रसिद्धाः आलंकारिकाः अस्माभिः सह संयोजिताः सन्ति। पूर्णचंद्र उपाध्याय महोदयाः संयोजिताः सन्ति। मातृकल्पाः सावित्री महोदयाः अस्माभिः सह संयोजिताः सन्ति। पुनश्च अस्य कार्यक्रमस्य निदेशकाः उमाकान्त पंडा महोदयाः संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः अहम् अत्र धन्यवादं कृतज्ञतां विनिवेदयामि व्यासश्री परिवारपक्षतः। पुनश्च आगामिनि भानुवासरे यदि कापि सूचना स्यात् तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते सूचनाम् उपस्थापयन्तु, अन्यथा वयम् अग्रे गच्छामः। आचार्य। अस्तु, धन्यवादाः आचार्यः प्रशांत कुमार महला महोदयः। वस्तुतः सम्यक्तया एव इमे शशिकान्त द्विवेदी महोदयाः महादेव शास्त्रीवर्याणां परिचयं पुनश्च काव्यकृतिं च उपस्थापितवन्तः। तत्र बहवः विषयाः सन्ति यत्र तु गवेषकाः स्वकीयं गवेषणकार्यं कर्तुं प्रभवेयुः, अतः ते धन्यवादार्हः। आगामिनि भानुवासरे पश्यामः। आचार्य सोमनाथ दास महोदय यदि सिद्धा भविष्यन्ति तर्हि वानकी महाकाव्यस्य उपरि चर्चा भविष्यति। अयमपि विषयः नवीनः विषयः स्यात्। इदानीं शान्तिपाठस्य कालः। अहम् अनुरुन्धे बानकी महाकाव्यस्य बानकी महाकाव्यस्य तु मम अधीने सः डॉक्टर प्रसन्न कुमार पंडा महोदयः कृतवान्। डॉक्टर प्रसन्न कुमार पंडा महोदयं वदतु, सोऽपि वदिष्यति, सः रिसर्च् स्कॉलर। सोऽपि वदिष्यति। सोमनाथ अङ्गीकरोति। सोमनाथ तेषां सामग्रिकतया कर्तुम् अस्माभिः प्रार्थितम्। तर्हि GSR कृष्णमूर्ति महोदयानाम्। आम् अस्तु, पश्यामः। इदानीं शान्तिपाठस्य कालः समागतः। अहम् अनुरुन्धे शान्तिपाठम्। श्री गुरुभ्यो नमः। हरि ओम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधयः शांतिः, वनस्पतयः शांतिः, विश्वे देवाः शांतिः, ब्रह्म शांतिः, सर्वं शांतिः, शांतिरेव शांतिः, शांतिरेधि। शांतिः शांतिः शांतिः। ओम शांति। सर्वेभ्यो नमो नमः। अस्तु, इदानीं सर्वे उद्घाटयन्तु। विश्वकल्याणार्थं वयं प्रार्थनां करिष्यामः। सर्वे भवन्तु जयतु व्यासायनं जयतु अनुसंधानम। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। आगामिनि भानुवासरे नमो नमः। नमो नमः।